यस्मिन् जगत्सर्वमिदं विभाति यश्चाप्यनन्यः सकलप्रपञ्चात् तिलेषु तैलोपममास्थितं त्वां श्रीचन्द्रमौलीश्वरमाश्रयामः। अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोस्त्वां सर्वभूत स्थितमात्मरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः। अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोस्त्वां सर्वभूत स्थितमात्मरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः। श्रीचन्द्रमौलीश्वरमा।